ॐ श्री गणेशाय नमः। श्री शंकराचार्य विरचितं गजानन स्तोत्रम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सातानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा। योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते। विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते। मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे। शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते। सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता। विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने। मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च। अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा। योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते। विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते। मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे। शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते। सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता। विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां परिरूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते। विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सातानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां परिरूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सातानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां परिरूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकायते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकायते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय। गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सातानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभुवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गदः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतप्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नतत्पा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः। तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सा तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्।